श्री अय्यप्प अष्टोत्तर शत नामवळि। ओं महाशास्त्रे नमः। ओं महादेवाय नमः। ओं महादेवसुताय नमः। ओं अव्ययाय नमः। ओं लोककर्त्रे नमः। ओं लोकभर्त्रे नमः। ओं लोकहर्त्रे नमः। ओं परात्पराय नमः। ओं त्रिलोकरक्षकाय नमः। ओं धन्विने नमः। ओं तपस्विने नमः। ओं भूतसैनिकाय नमः। ओं मंत्रवेदिने नमः। ओं महावेदिने नमः। ओं मारुताय नमः। ओं जगदीश्वराय नमः। ओं लोकाध्यक्षाय नमः। ओं अग्रगण्याय नमः। ओं श्रीमते नमः। ओं अप्रमेयपराक्रमाय नमः। ओं सिंहारूढ़ाय नमः। ओं गजारूढ़ाय नमः। ओं हयारूढ़ाय नमः। ओं महेश्वराय नमः। ओं नानाशास्त्रधराय नमः। ओं अंधाय नमः। ओं नानाविद्या विशारदाय नमः। ओं नानारूपधराय नमः। ओं वीराय नमः। ओं नानाप्राणिनिषेविताय नमः। ओं भूतेशाय नमः। ओं भूतिदाय नमः। ओं भृत्याय नमः। ओं भुजंगाभरणोज्ज्वलाय नमः। ओं इक्षुधन्विने नमः। ओं पुष्पबाणाय नमः। ओं महारूपाय नमः। ओं महाप्रभवे नमः। ओं मायादेवीसुताय नमः। ओं मान्याय नमः। ओं महनीयाय नमः। ओं महागुणाय नमः। ओं महाशैवाय नमः। ओं महारुद्राय नमः। ओं वैष्णवाय नमः। ओं विष्णुपूजकाय नमः। ओं विघ्नेशाय नमः। ओं वीरभद्रेशाय नमः। ओं भैरवाय नमः। ओं षण्मुखप्रियाय नमः। ओं मेरुशृंगसमासीनाय नमः। ओं मुनिसंघनिषेविताय नमः। ओं देवाय नमः। ओं भद्राय नमः। ओं जगन्नाथाय नमः। ओं गणनाथाय नमः। ओं गणेश्वराय नमः। ओं महायोगिने नमः। ओं महामायिने नमः। ओं महाज्ञानिने नमः। ओं महास्थिराय नमः। ओं देवशास्त्रे नमः। ओं भूतशास्त्रे नमः। ओं भीमहासपराक्रमाय नमः। ओं नागहाराय नमः। ओं नागकेशाय नमः। ओं व्योमकेशाय नमः। ओं सनातनाय नमः। ओं सगुणाय नमः। ओं निर्गुणाय नमः। ओं नित्याय नमः। ओं नित्यतृप्ताय नमः। ओं निराश्रयाय नमः। ओं लोकाश्रयाय नमः। ओं गणाधीशाय नमः। ओं चतुष्षष्टिकलामयाय नमः। ओं ऋग्यजुःसामाथर्वात्मने नमः। ओं मल्लकासुरभञ्जनाय नमः। ओं त्रिमूर्तये नमः। ओं दैत्यमधनाय नमः। ओं प्रकृतये नमः। ओं पुरुषोत्तमाय नमः। ओं कालज्ञानिने नमः। ओं महाज्ञानिने नमः। ओं कामदाय नमः। ओं कमलेक्षणाय नमः। ओं कल्पवृक्षाय नमः। ओं महावृक्षाय नमः। ओं विद्यावृक्षाय नमः। ओं विभूतिदाय नमः। ओं संसारतापविच्छेत्रे नमः। ओं पशुलोकभयंकराय नमः। ओं रोगहन्त्रे नमः। ओं प्राणदात्रे नमः। ओं परगर्वविभञ्जनाय नमः। ओं सर्वशास्त्रार्थ तत्त्वज्ञाय नमः। ओं नीतिमते नमः। ओं पापभञ्जनाय नमः। ओं पुष्कलापूर्णासंयुक्ताय नमः। ओं परमात्मने नमः। ओं सतांगतये नमः। ओं अनंतादित्यसंकाशाय नमः। ओं सुब्रह्मण्यानुजाय नमः। ओं बलिने नमः। ओं भक्तानुकंपिने नमः। ओं देवेशाय नमः। ओं भगवते नमः। ओं भक्तवत्सलाय नमः।